आप्यायस्मन्द्रेण यसेतो आप्यायसोमेन्द्रे विश्वतस्व विश्वदाराजस्य संगते ईशानेन अभिमन्त्र्या ईशानः सर्वविद्यानामीश्वर ईशानः सर्वविद्यानां सर्वभूतानां ब्रह्मः शिवो मे अस्तु सदा शिवो एवं पूर्वे सदा शिवतत्त्वगोष्ठाय मदिगोष्ठम् ओमहां शान्तमात्राय मदिमात्रम् तत्र तधीन् तदिक्रामण्यमन्त्रेण विन्यसेतो तदिक्रामण्योकारशो जिष्पारस्य वासनाय सर्वनामकारकर्तनाय कौशुदारशुदमन्त्रेण पुरुषेणाभिमन्त्र्या तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् दक्षिणे ओमहां दक्षिणे विद्यातत्त्वगोष्ठाय नमः इति गोष्ठम् ओमहां देववक्त्राय नमः इति पात्रम् तत्र कृतम् शुक्रमसेति मन्त्रेण ओम शिवस्य देवो वस्त्रविदात्मनात्मक्षत्रेण पवित्रेण सूर्यस्करश्मिभिः अघोरेणाभिमन्त्र्या अघोरेभ्यो अघोरेभ्यः सर्वश्रेभ्यो नमस्ते रुद्ररूपेभ्यः ओम उत्तरे ओमहां पुरुषत्वगोष्ठाय गोष्ठम् ओमहां तत्त्वोदकमात्राय दिवात्रम् तत्र गोमूत्रम् गायत्रे गायत्र्यां यसेतो तत्सर्वरे भर्गोदेवस्य धीमहि वामदेवेनाभिमन्त्र्या वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलकरणाय नमः भोमकरणाय नमः भोमलाय नमः भोमलप्रवदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः ओमहां पश्चिमे ओमहां कालतत्त्वगोष्ठाय मदिगोष्ठम् अमृतात्मकात्राय मदिपात्रम् तत्र गोमयम् गन्धद्वारामितिन्यसेतो गन्धद्वारान्तराधृशानित्यवस्तान्तरीषिणी ईश्वरीगो सर्वभूतानां श्रियम् सद्यो जातेनाभिमन्त्र्या सद्यो दानो प्रपद्यामि सद्यो दानाय मे नमो नमः भवे भवेनादितो मे स्वाहा भगवतवाय नमः ईशान्ये ओमहां प्रकृतत्वगोष्ठाय गोष्ठम् ओमहां अव्यक्तपात्राय नमः इति पात्रम् तत्र कुशोदकम् देवस्यत्वेति विन्यसे देवस्यत्वासवेदप्रसवे देवस्यत्वासवेदप्रसवे पुष्पास्ताभ्यां नमो हिरण्यमावेरण्यवर्णाय हिरण्यरूपाय हिरण्यपदे निगापतये उमापतये पशुपतये नमो नमः ओम नमः शिवाय ओम महामर्वकर्कटाय नमः वज्रगव्याधिष्ठानदेवताभ्यो नमः ज्ञानवाहनादि षोडशोपचारपूजां समर्पयामि षडङ्गमन्त्रैरभिमन्त्र्या ओम महाहृदयाय ओम महाशरसे नमः ओम रामष्टाय ओम रैङ्गवजाय ओम नेत्रत्रयाशुर ओम हस्ताय भूमदीं संहारमार्गेणन्ते शिवगायत्री कुशोदकं च संयोज्य ओम हां ह्रीं सद्यो जाता वामदेवाभ्यां स्वाहा वामदेव తీసుకొని గోమూత్రంలో తిప్పు ఇది గోమయం గోమూత్రే యోజయేతో ఓం హ్రీం హూం వామదేవ అఘోరాభ్యాం స్వాహా ఇది గోమూత్రం ఘృతే యోజయేతో ఓం హూం హైం अघोर तत्पुरुषाभ्यां स्वाहा इति कृतं दधिनियोजयेतो ओम हैं हौं तत्पुरुषे ईशान्याभ्यां स्वाहा इति दधि पयसे योजयेतो पयसे योजयेतो आंजनेय इंगा मुझे आंजनेयाय विद्महे वायुपुत्राय धीमहि तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि ओम नमो शिवाय नमः हरिवर्णवर्णनाय नमः इति कुशोदकं पंचगव्ये योजयेतो तस्योपरि कुशैराच्छाद्या
समिधाभिमन्त्रया एतभिमन्त्रया अस्मनायवडो इत्यभिमन्त्रया संलब्धं कृत्वा देवस्यार्थं प्रायस्तविषयमूलेन स्तोत्रशतमन्त्र्या देवस्यार्थं त्रिपादोर्ध्वेधाय तर्पैलाक्षाद्यामन्तकवेन यागेश्वरमहिमन्त्र्या गणपति देव्यमापं यजमानाचार्यार्गंसकभाजकापशारके शरीरसुखियं धम्मञ्जनम्य कुशोदकञ्च यत्त्वगस्तिगदे मन्त्रेण वासयेत् ఏమయ్యారంటే ఇది మన శరీర శుద్ధి అర్థం ఇందా చెప్పినట్టుగా సకల మండప శుద్ధి అర్థం అని చెప్పి దాంట్లో ఉన్న అర్థం ఇందాకేం చేసాం పుణ్యావాసం నీళ్ళు పైన జరుగుతున్నాం